नमस्ते प्रिय प्रेक्षकाः। अत्र कल्याणवर्मण विरचितात् सारावलीति ज्योतिषग्रन्थात् 18 अध्यायात् समुद्धृतः 19विंशतितमः श्लोकः अहमत्र पठामि। भवन्तः सर्वे श्लोकम् इमं पठन्तु। ततः परम् अहम् अस्य व्याख्यानं च करोमि। तिमिरामयी दरिद्रः परान्नम् अभियाजते सदा दीनः मलिनयति बन्धुवर्गं कुजार्की बुध जीव क्षिम किरणैः। अतः श्लोकस्य सारांशः इत्थम् आचार्यः समर्थयति। अत्र पञ्चग्रहाणां योगे जातः नरः समीचीनरीत्या स्वजीवितं नेतुं शक्यः न भवति, सः अशक्तः एव। अत्र पञ्चग्रहेषु के ग्रहाः अन्तर्गच्छन्ति इति चिन्तां च अहं कुर्मः। अत्र श्लोकेऽस्मिन् पञ्चग्रहेषु द्वौ पापग्रहौ, अत्र कुजः शनिश्च पापग्रहौ। शुभग्रहेषु सोमः सोमपुत्रः बुधः गुरुश्च आगच्छन्ति। अत्र योगेऽस्मिन् जातः नरः कः भवति? सः सर्वदा तिमिरामयी भवति। सः तिमिरमिति आमयेन युधः भवति। सः तिमिरमिति नेत्ररोगी भवति, नेत्ररोगेण पीडितः भवति। पुरातनकाले नेत्ररोगे अत्यन्तं भयानकं भवति तिमिर आमयः, नेत्ररोगः भवति। अत्र योगेऽस्मिन् जातः तिमिररोगेण सुपीडितः भवति इत्यर्थः। पुनः सः स्वभोजनार्थं परान्नं याजते। अत्यन्तं दीनः सन् सः स्वस्य भोजनार्थम् अन्यस्य पुरतः गच्छति, भिक्षां नयति च इत्यर्थः। यदि सः अस्य पुत्रः बान्धवाः समाजे अभिमानरीत्या एव जीवन्ति, तथापि अस्य जनस्य प्रवर्तनं कर्म विपरीतरूपेण एव वर्तते। अतः एव सः स्वबन्धुवर्गं मलिनयति च, स्वबन्धुवर्गं मलिनं करोति अयं जनः इत्यर्थः। योगः अत्र सुयोगः न, अत्र योगेऽस्मिन् असमीचीनत्वमेव सर्वत्र वर्तते। धन्यवादः।